श्रीमते रामानुजाय नमः। स्वादयन्निह सर्वेषां त्रय्यन्त्रार्थं सुदुर्ग्रहं स्तोत्रयामास योगीन्द्रस्तं वन्दे यामुनाह्वयम्। नमो नमो यामुनाय यामुनाय नमो नमः। नमो नमो यामुनाय यामुनाय नमो नमः। नमो यामुनपादाब्ज रेणुभिः पावितात्मने विदिताखिलवेद्याय गुरवे विदितात्मने। नमो चिन्त्याद्भुताक्लिष्टज्ञानवैराग्यराशये नाथाय मुनये गाध भगवद्भक्तिसिन्धवे। तस्मै नमो मधुजिदङ्घ्रिसरोजतत्त्वा ज्ञानानुरागमहिमातिशयान्तसीम्ने नाथाय नाथमुनयेऽत्र परत्र चापि नित्यं यदीयचरणौ शरणं मदीयम्। भूयो नमो परिमिताच्युतभक्तितत्त्वा ज्ञानामृताब्धिपरिवाहशुभैर्वचोभिः लोकेऽवतीर्णपरमार्थसमग्रभक्ति योगाय नाथमुनये यमिनां वराय। तत्त्वेन यश्चिदचिदीश्वरतात्स्वभाव भोगापवर्गतदुपायगतिरुदारः सन्दर्शयन्निरमिमीतपुराणरत्नं तस्मै नमो मुनिवराय पराशराय। माता पिता युवतयस्तनया विभूति सर्वं यदेव नियमे न मदन्वयानाम्। आद्यस्य न कुलपतेर्वकुलाभिरामं श्रीमत्तदङ्घ्रियुगलं प्रणमामि मूर्ध्ना। यन्मूर्ध्नि मे श्रुतिशिरस्सु च भाति अस्मिन् अस्मन्मनोरथपथ सकलसमेति। स्तोष्यामि न कुलधनं कुलदैवतं तत्पादारविन्दमरविन्दविलोचनस्य। तत्त्वेन यस्य महिमार्णवशीकराणो शक्यो न मातुमपि सर्वपितामहाद्यैः। कर्तुं तदीयमहिमस्तुतिमुद्यताय मह्यं नमोऽस्तु कवये निरपत्रपाय। यद्वाश्रमावधियथा मतिवाप्यशक्त स्तौमेवमेव खलु तेऽपि सदा स्तुवन्तः। वेदाश्चतुर्मुखमुखाश्च महार्णवान्त कुमज्जतोरणुकुलाचलयोर्विशेषः। किञ्चैष शाक्त्यतिशये ननु तेऽनुकम्प्य स्तोतापितु स्तुतिकृते न परिश्रमेण।
तत्राश्रमस्तु सुलभो मम मन्दबुद्धे रीत्युद्यमोऽयमुचितो मम चाब्जनेत्र नावेक्षसे यदि ततो भुवनान्यमुनि नालं प्रभो भवितुमे वकुतः प्रवृत्तिः एवं निसर्गसुहृदि त्वयि सर्वजन्तो स्वामिन्न चित्रमिदमाश्रितवत्सला त्वं स्वाभाविकानवधिकातिशयेषि त्रित्वं नारायण त्वयि न मृष्यति वैदिकः का ब्रह्मा शिवा शतमख परमस्वराडी तेऽपि यस्य महिमार्णवविपृशस्ते का श्रीश्रिया परमसत्त्वसमाश्रया का पुण्डरीकनयनः पुरुषोत्तमः कस्यायुतायुतशतै ककलांशकांशे विश्वं विचित्रचिदचित् प्रविभागवृत्तम् वेदापहार गुरुपातकदैत्यपीडा द्यापद्विमोचनमहिष्ठफलप्रदानै कोऽन्य प्रजा पशुपति परिपातिकस्य पादोदकेन सशिव स्वशिरोधृतेन कास्योदरे हरविरिञ्चिमुखा प्रपञ्च को राक्षति मम जनिष्ठचकस्य नाभे क्रान्त्वा निगीर्य पुनरुद्गिरति त्वदन्या काकेन चैष परवा नीतिशक्यशङ्कः त्वां शीलरूपचरितै परमप्रकृष्ट सत्त्वेन सात्विकतया प्रबलैश्च शास्त्रैः प्रख्यातदैव परमार्थविदां मतैश्च नैवासुरा प्रकृतया प्रभवन्ति बोद्धुम् उल्लङ्घिता त्रिविधसि मसमातिशायि सम्भावनं तव परिरढिमस्म भावम् मायाबलेन भवतापि निगूह्यमानं पश्यन्ति केचिदनिशं त्वदनन्यभावा यदण्डमण्डान्तरगोचरं च यत् दशोत्तराण्यावरणानि यानि च गुणाप्रधानं पुरुषं परं पदम् परात् परं ब्रह्म च ते विभूतयः वशीवदान्यो गुणवान् ऋजुषुचेर्मृदुर्दयालुर्मधुरस्थिरसम कृतिकृतज्ञस्त्वमसि स्वभावतः समस्तकल्याणगुणामृतो दधिः उपर्युपर्याब्जभुवोऽपि पुरुषान्
प्रकल्प्यते ये शतमित्यनुक्रमात् गिरस्त्वदेकैकगुणावधीप्सया सदा स्थिता नोद्यमतोऽतिशेरते त्वदाश्रितानां जगदोद्भवस्थिति प्रणाश संसारविमोचनादयः भवन्ति लीलाविधयश्च वैदिका त्वदीयगम्भीरमनोनुसारिणः नमो नमो वाङ्मनसातिभूमये नमो नमो वाङ्मनसैकभूमये नमो नमोऽनन्तमहाविभूतये नमो नमोऽनन्तदयैकसिन्धवे न धर्मनिष्ठोऽस्मि न चात्मवेदी न भक्तिमां त्वच्चरणारविन्दे आकिञ्चनोऽनन्यगतिशरण्या त्वत्पादमूलं शरणं प्रपद्ये न निन्दितं कर्म तदस्ति लोके सहस्रशो यन्न मया व्यधायि सोऽहं विपाकावसरे मुकुन्द क्रन्दामि सम्प्रत्यगतिस्तवाग्रे निमज्जतोऽनन्तभवार्णवान्त चिराय मे कुलमिवासि लब्धः त्वयापि लब्धं भगवन्निदानीम् अनुत्तमं पात्रमिदं दयायाः अभूतपूर्वं मम भावि किं वा सर्वं सहे मे सहजं हि दुःखम् किन्तु त्वदग्रे शरणागतानां पराभवो नाथन तेऽनुरूपः निरासकस्यापि न तावदुत्सहे महेशहातुं तव पादपङ्कजम् रुषानिरस्तोऽपि शिशुस्तनन्धयो न जातु मातुश्चरणौ जिहासति तवामृतस्यन्दिनि पादपङ्कजे निवेशितात्मा कथमन्यदिच्छति स्थितेरविन्दे मकरन्दनिर्भरे मधुव्रतो नेक्षुरसं हि वीक्षते त्वदङ्घ्रिमुद्दिश्य कदापि केनचित् यथा तथा वापि सकृत्कृतोऽञ्जलिः तदैव मोष्णात्यशुभान्यशेषता शुभानि पोष्णाति न जातु हीयते उदीर्णसंसारदवाशु सूक्षणिं क्षणेन निर्वाप्य परां च निर्वृतिम् प्रयच्छति त्वचरणारुणाम्बुजा द्वयानुरागामृतसिन्धुशीकरा विलासविक्रान्तपरावरालयं नमस्यदार्तिक्षपणे कृताक्षणं धनं मदीयं तव पादपङ्कजं
कदा नु साक्षात्करवाणि चक्षुषा कदा पुनः शङ्खरथाङ्गकल्पका ध्वजारविन्दाङ्कुशवज्रलाञ्छनम् त्रिविक्रमत्वचरणाम्बुजद्वयं मदीयमूर्ध्नानमलङ्करिष्यति विराजमानोज्ज्वलपीतवाससं स्मितातशिशूनसमामलच्छविं निमग्ननाभिं तनुमाध्यमुल्लसद् विशालवक्षस्थलशोभिलक्षणम् चकासतं जाकिणकर्कशैशुभैः चतुर्भिराजानुविलम्बिभिर्भुजैः प्रियावतं सोत्पलकर्णभूषणाश्लथालकाबन्धविमर्दशंसिभिः उदग्रपीनां सविलम्बिकुण्डला लकावलीवन्धुरकम्बुकन्धरं मुखश्रियान्यकृतपूर्णनिर्मला मृतांशुबिम्बाम्बुरुहोज्ज्वलश्रियम् प्रबुद्धमोग्धाम्बुजचारुलोचनम् सविभ्रमभ्रुलतमोज्ज्वलाधरं शुचिस्मितं कोमलगण्डमुन्नसं ललाटपर्यन्तविलम्बितालकं स्फुरत्किरीटाङ्गदहारकण्ठिका मणीन्द्रकाञ्चीगुणनूपुरादिभिः रथाङ्गशङ्खासिगदाधनुर्वरैर्लसत्तुलस्य वनमालयोज्ज्वलं चकर्थयस्य भवनं भुजान्तरं तव प्रियं धाम यदीयजन्मभूः जगत्समस्तं यदपाङ्गसंश्रयं यदर्थमम्भोधिरमन्थ्यबन्धि च स्ववैश्वरूप्येण सदानुभूतया प्यपूर्ववद्विस्मयमादधानया गुणेन रूपेण विलासचेष्टितैः सदा तवैवोचितया तव श्रिया तया सहासीनमनन्तभोगिनी प्रकृष्टविज्ञानवलैकधामनि फणामणिव्रातमयूखमण्डल प्रकाशमानोदरदिव्यधामनि निवासशय्यासनपादुकां शुको पधानवर्षातपवारणादिभिः शरीरभेदैस्तव शेषतां गतैर्यथोचितं शेष इतिर्मते जनैः दाससखावाहनमासनं ध्वजो यस्ते वितानं व्यजनं त्रयीमयः उपस्थितं तेन पुरोगरुत्मता त्वदङ्घ्रिसम्मर्दाकिणाङ्कशोभिना
त्वदीयभुक्तो जितशेषभोजिना त्वया निसृष्टात्मभरेण यद्यथा प्रियेण सेनापतिनान्यवेदितत् तथानुजानन्तमुदारवीक्षणैः हताखिलक्लेशमलैः स्वभावतः सदानुकूल्यैकरसैस्तवोचितैः गृहीततत्तत्परिचारसाधनैर्निषेव्यमाणं सचिवैर्यथोचितम् अपूर्वनानारसभावनिर्भर प्रबोधयामोग्धविदग्धलीलया क्षणाणुवत्क्षिप्तपराधिकालया प्रहर्षयन्तं महिषीं महाभुजम् अचिन्त्य दिव्याद्भुतनित्ययौवना स्वभावलावण्यमयामृतोदधिं श्रिया श्रियं भक्तजनैकजीवितं समर्थमापत्सखमर्थिकल्पकम् भवन्तमेवानुचरन्निरन्तरं प्रशान्तनिःशेषमनोरथान्तरः कदाहमैकान्तिकनित्यकिङ्करा प्रहर्षयिष्यामि सनाथजीवितः धिगशुचिमविनीतं निर्दयं मामलजं परमपुरुषयोऽहं योगिवर्याग्रगण्यैः विधिशिवसनकाद्यैर्ध्यातुमत्यन्तदूरं तव परिजनभावं कामये कामवृत्तः अपराधसहस्रभाजनं पतितं भीमभवार्णवोदरे अगतिं शरणागतं हरे कृपया केवलमात्मसात् कुरु अविवेकघनान्धदिं मुखे बहुधा सन्ततदुःखवर्षिणी भगवन् भवदुर्दिने पथा स्खलितं मामवलोकयाच्युत न मृषा परमार्थमेव मे शृणु विज्ञापनमेकमग्रतः यदि मे न दयिष्यसे ततो दयनीयस्तव नाथ दुर्लभः तदहं त्वदृतेन नाथवान् मदृते त्वं दयनीयवान्न च विधिनिर्मितमेतदन्वयम् भगवन् पालय मास्मजीहपः वपुरादिषु योऽपि कोऽपि वा गुणतोऽसानि यथा तथाविधः तदयं तव पादपद्मयो रहमाद्यैव मया समर्पितः मम नाथ यदस्ति योऽस्म्यहं सकलं तद्धितवैव माधव नियतस्वमिति प्रबोधधि
रथवा किन्नु समर्पयामि ते अवबोधितवानिमां यथा मयि नित्यं भवदीयतां स्वयं कृपयैवमनन्यभोग्यतां भगवन् भक्तिमपि प्रयच्छ मे तव दास्य सुखैकसङ्गिनां भवने स्वस्त्वपि कीटजन्म मे इतरावसथेषु मा स्म भूदपि मे जन्म चतुर्मुखात्मना सकृद्वदाकारविलोकनाशया त्रीणि कृतानुत्तमभुक्तिमुक्तिभिः महात्मभिर्मामवलोक्यतां नया क्षणेऽपि ते यद्विरहोति दुःसह न देहं न प्राणान् न च सुखमशेषाभिलषितम् न चात्मानं नान्यत् किमपि तव शेषत्वविभवात् बहिर्भूतं नाथ क्षणमपि सहेयातु शतधा विनाशं तत्सत्यं मधुमथन विज्ञापनमिदं दुरन्तस्यानादेरपरिहरणीयस्य महतो विहीनाचारोऽहं नृपशुरशुभास्यास्पदमपि दयासिन्धो बन्धो निरवधिकवात्सल्यजलधे तव स्मारं स्मारं गुणगणमितीच्छामि गतभिः अनिच्छन्नाप्येवं यदि पुनरितीच्छन्निवरजा तमश्चन्नश्चाद्मास्तुतिवचनभङ्गिमरचयम् तथापीत्थं रूपं वचनमवलम्ब्यापि कृपया त्वमेवैवं भूतं धरणिधर मे शिक्षय मनः पिता त्वं माता त्वं दयिततनयस्त्वं प्रियसुहृत् त्वमेव त्वं मित्रं गुरुरपि गतिश्चासि जगतां त्वदीयस्त्वद्भृत्यस्तव परिजनस्त्वद्गतिरहं प्रपन्नश्चैवांसत् यहमपि तवैवास्मि भरः जनित्वाहं वंशे महति जगति ख्यातयशसां शुचीनां युक्तानां गुणपुरुषतत्त्वस्थितिविदां निसर्गादेव त्वत् चरणकमलैकान्तमनसाम् अधोधापात्मा शरणदनिमज्जामि तमसि अमर्यादाक्षुद्रश्चलमतिरसूया प्रसवभू कृतघ्नो दुर्मानी
स्मर परवशो वञ्चनपर नृशंसा पापिष्ठ कथमहमितो दुःखजलधे अपारादोत्तीर्णस्तव परिचरेयं चरणयोः रघुवर यदभूस्त्वं तादृशो वायसस्य प्रणत इति दयालुर्यस्य चाद्यैष कृष्ण प्रतिभवमपराधुर्मुग्धसायुज्यदोभू वद किमुपदमागस्तस्य तेऽस्तीक्षमायाः ननो प्रपन्ना सकृदेवनाथ तवाहमस्मीति च याचमानः तवानुकम्प्य स्मरता प्रतिज्ञां मदेकवर्जं किमिदं व्रतं ते अकृत्रिमात्वाच्चरणारविन्द प्रेम प्रकर्षावधिमात्मवन्तम् पितामहं नाथ मुनिं विलोक्य प्रसीद माद्व्रेतमचिन्तयित्वा यत्पदाम्भोरुहध्याना विध्वस्ताशेषकल्मषः वस्तुतामुपयातोऽहं यामुनेयं नमामि तम्।